आचमनम् ॐ अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः अङ्गवन्दनं केशव नारायण माधव गोविन्द विष्णो मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर पवित्रम् धृत्वा दर्भेश्वासीनः प्रार्थना, गणपतिप्रार्थना शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं, प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये प्राणायामः भूः ॐ भुवः सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरे भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवः सुवरोम् सङ्कल्पः ममोपात्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं शुभे शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यवहारिके प्रभवादीनां षष्ठ्याः संवत्सराणां मध्ये शुभकृत्नामसंवत्सरे दक्षिणायने ग्रीष्मऋतौ कर्कटकमासे शुक्लपक्षे चतुर्दश्योपरि पौर्णमास्यायां शुभतिथौ वासरस्तु गुरुवासरयुक्तायाम् श्रवणनक्षत्रयुक्तायाम् आयुष्मान्नामयोग वणिज तदुपरि भद्रकरणयुक्तायाम् एवं गुणविशेषण विशिष्टायाम् अस्यां चतुर्दश्योपरि पौर्णमास्यायां शुभतिथौ तैष्याम् पौर्णमास्यायाम् शुभति अध्याय उत्सर्जन अकरण प्रायश्चित्तार्थम् अष्टोत्तर शत कामो कार्षीत् मन्युरकार्षीत् इति महामन्त्रजपं करिष्ये कामोकार्षीत् मन्युरकार्षीन्नमो नमः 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 कामोकार्षीत् मन्युरकार्षीं न मो नमः कामोकार्षीत् मन्युरकार्षीन्नमो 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 नमः कामोकार्षीत् मन्युरकार्षीं नमो नमः कामोकार्षीत् मन्युरकार्षीन्नमो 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 नमः कामोकार्षीत् मन्युरकार्षीं नमो नमः कामोकार्षीत् मन्युरकार्षीन्नमो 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 नमः